अथ कीलकम्। ओम अस्य श्रीकीलकमन्त्रस्य शिवऋषि अनुष्टुप् छन्द श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे पाठे विनियोग। ओम नमः चण्डिकाय। मार्कण्डेय उवाच। ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विजानीयानां मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सत्तं जाप्य तत्परः। सिद्धयन्तु चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्धयति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धयेत् सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्धयन्ति लोकशङ्कामिमां हर। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारस। समाप्तिर्न च पुण्यस्य तां यथावनियन्त्रणां। सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यथेषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं। यो निष्कीलां विधायेनां नित्यं जपति संस्फुटं। स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवाप्यततस्तस्य भयं क्वापि ह जायते। नापमृत्युवसंयाति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधे। सौभाग्यादि च यत्किञ्चिद् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यते भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः अस्तूयते सा न किञ्जने। अथ देव्याः कीलकस्तोत्रम्। ओम तत्सत्।